ॐ श्रीगुरुभ्यो नमः हरिः ॐ अथ सर्पसूक्तपारायणम् ओम् अमी बहवा आस्तोष्पते विश्वा रूपाण्या आविहन् सखा आशुषेवा एधिनः यदर्जुनसारमे यदतः पीषङ्गयच्छासे वी एवभ्राजन्तरिष्टज उपस्रक्वे एषु वप्सातो निषु स्वाप स्तेनम्रायसारमेजतस्कारम् वा पुनः सदा स्तोत्रोनिन्द्रस्य रायसि किमस्मान्दुत्सुनायसे निषु स्वाप त्वंसूऊकरस्यादर्द्रुहितपादर्दर्तुसूकरः स्तोत्रोनिन्द्रस्य राजसि किमस्मान्दुच्छुनायसे निषु स्वापा सस्तु माता सस्तु पिता सस्तुष्पा सस्तु विष्पतीः सस्तु स सर्वे ज्ञातयः सस्त्वयमभितो जनाः य आस्ते यश्च चराति यश्च पश्याति नो जनाः तेषाम् सम्हन्मो अक्षाणि यथेदम् हर्म्यम् तथा सहस्रा शृङ्गो वृषभो यः सा मुद्रा दुदाचारत् वयन्निजनान् स्वापयामसि प्रोष्ठेशया वह्येषया नारीर्यास्तल्पशीवारीः स्त्रिजो याः पुण्या गन्धास्ताः सर्वा स्वापयामसि स्वप्नः स्वप्नाधिकराणे सर्वम् स्वापयाव्यू उषञ्जाग्रियामहम् अजागरो नाम सर्पः महान् तस्मिन् सर्पसुधी सर्पः सुधीतस्ते नत्वा स्वापयामसि सर्पः सर्पो अजगारः सर्पिराविशो महान् तस्य सर्पात्सिन्धवस्तस्यागाधमाशीमही कालिको नाम सर्पो नवनागसहस्राबः यमुनहृदेहासो जातो यो यणवाहनः यदि कालिकादूतस्य जदिकाः कालिकाद्भायात् जन्मा भूमिमातिक्रान्तो निर्बिषो यातिकाळिकः आया आहीन्द्रपथिभिरीलितेभिर्यज्ञमिमन्नो भागधेयम् जुषस्व तृप्ताञ्जाहुर्मातूळस्येवयोषा आभागस्तेऽपैष्पसेयीवपामीव यशस्कारम् बलावन्तम् प्रभुत्वन्तमेव राजाधिपतिर्बभूव सङ्कीर्णनागाश्वपतिर्नराणाम् सुमङ्गल्यम् सततम् दीर्घमायुः कर्कोटको नाम सर्पो यो दृष्टीविष उच्याते तस्य सर्पस्य सर्पत्वम् तस्मै सर्प ते ये चने दिवो ये वा सूर्यस्य रश्मिषु येषामप्सु सदः कृतम् तेभ्यः सर्पेभ्यो नमः या इषा वो यातुधाना ये, ये वा वटेषु ये वाआ वटेषुषेरातेभ्यः सर्पेभ्यो नमः नमो अस्तु सर्पेभ्यो ये के चापृथिवीमनु ये अन्तरिक्षे ये दिवि तेभ्यः सर्पेभ्यो नमः उग्रायुधाः प्रमातिनः प्रवीरामायाविनो बलिनो मिच्छामानाः ये देवानसूराः न पराभावन्तां स्पम् वज्रेण मघवन्निवारय नवकुलाय विद्महे विषदन्ताय धीमहि तन्नः सर्पः प्रचोदयात्